खड्गं च मृगदेषु चाप परिधान चूलं वशं निर्शिरा शङ्खं चन्दधतीकरैस्त्रिनयनं सर्वाङ्गभूषावृतां नीलाश्मद्युतिमास्य दण्डं शक्तिमसिञ्च चर्म जलजं घण्टासुराभाजनं शूलं पाशुषु दर्शने च दधति हस्ते प्रसन्नाननां सेवे सैर्यभवर्तरे विहमः लक्ष्मीं सरोजस्थितां शूलिहलानि शङ्खमुशले चक्रं धनुसायकं हस्ताब्जैर्दधतीं घनान्तविलस चीतांशुतुल्यप्रभां गौरी देह समुद्भवां त्रिजगता मनुभजे शुंभानि दैत्यार्दिनी उदियत् भानुसहस्रदान्तिमरुणात् क्षौमांसियो मालिकां रक्तालिप्तपयोधरां जपवतीं विद्यामहीतिं वरम् हस्ताब्जैर्दधतीं त्रिनेत्रविलसत् वक्रारविन्दश्रियं देवपतयिमांशुरत्नमुकुटां वन्देरविन्दस्थितां नागाधीशरविष्टरां फणिफणोत् तञ्शूरुरा कुम्भकपालनीर्जकरां चन्द्राधचूडान्तरां सर्वाख्येसरिभैरवाङ्कनिलयां तद्मामतीं चिन्तये बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौचवरदा विभ्राणि बिन्दुशकला भरणं त्रिनेत्र मरिधाम्बिकेशमनिशं वपुराश्रयामि उत्तप्तेन रुचिरां रविचन्द्रवर्णिने नेत्रां धनुषरयुतां रम्यैर्भुजैश्च दधतीं शिवशक्तिरूपां कामेश्वरीं हृदि भजामि दितेन्दुलेखां गालर्विपयति बिन्दुकिरीटां तुङ्गपूजां नयनत्रययुक्तां स्मेरमुखीं वरे धनुकुशपश भीत
Thank you.